प्रिय प्रेक्षकाः नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। ताइलैंड कंबोडिया राष्ट्रयोः मितः सञ्जात सीमाविषय सम्बन्धिनि तर्क पश्चात्तले सीमादेशे स्थितस्य 11 वर्षपूर्वं निर्मितस्य विष्णुशिल्पस्य भग्नहेतोः विशदीकरणं कृत्वा ताई राष्ट्रं शिल्पस्थापितदेशस्य धर्मपर विषये प्राधान्यं नास्ति, अपि तु सुरक्षा विषयं परिगणय्य एव तत्रस्थात् शिल्पध्वंसनं कृतमिति ताई राष्ट्र अधिकारिणः अभिप्रयन्ति स्म। 14-द्विसहस्रतमवर्षे निर्मितं विष्णुशिल्पं यन्त्रसाहाय्येन एव भग्नं कृतम् अस्ति। ताई राष्ट्रस्य सीमाप्रदेशे चोंग अन माई देशे एव विष्णुशिल्पं स्थितमासीत्। कंबोडिया राष्ट्रञ्च विष्णुशिल्पदेशं तेषां सीमारेखा इति विशेषितवान् आसीत्। येनां वार्ताम् अवगणय्य स्वभूमौ अधिकारं स्थापितुमेव विष्णुशिल्पस्य ध्वंसनं कृतमस्ति। धर्मम् अभिभाव्य सर्वान् धर्मानपि तुल्यप्राधान्यतया पश्यन्तीति च ताई अधिकृतः प्रस्तौति स्म। विदेशराष्ट्रेभ्यः उपयोगशून्यानि सार्वजनीन आरोग्ये अत्यन्तं भीषणं कुर्वन्तीं भक्ष्यवस्तूनि भारतमानीय महापणस्थानेषु ऑनलाइन द्वारा च विक्रेतारः सप्तगूढ आगस्कारिणां संघान् दिल्ली राज्ये रक्षपुरुषाः निगृहीतवन्तः। यूके यूएस यूएई राज्येभ्यः एव अत्यन्तं मलिनपूरितं कालातिक्रान्तानि 4.3 कोटि रूप्यकाणां मूल्ययुक्तानि भक्ष्यवस्तूनि एव रक्षपुरुषेण निगृहीतानि सन्ति। मुख्य आसूत्रकं संघनेतारम् अभिभाव्य 7 आगस्कारीन् दिल्ली आपणपरिसरेषु सञ्जातपरिशोधनायाम् एव रक्षपुरुष संघेन निगृहीताः। विदेशे ब्रांड मूल्ययुक्तानां भक्षणपदार्थानां यथार्थ अन्तिमकालं गोपनं कृत्वा एव अपराधकर्मणि ते व्यापृताः सन्तीति रक्षपुरुषाः न्यवेदयन्। धन्यवादः।